यस्य कीर्तिरतुला भाग्यक्षये चाश्रयो धेनुः कामदुघारतिश्च विरहे नेत्रं तृतीयं च सा सत्कारायतनं कुलस्य महिमा रत्नैर्विना भूषणम् तस्मादन्यमुपेक्ष्य सर्वविषयं विद्याधिकारं कुरु। विद्यावैभवं प्रति श्रद्धाभावेन दत्तमनस्काः सुहृच्छ्रोतारः नमस्कारः। संस्कृतसाप्ताहिक्याः नवां शृङ्खलामादाय समुपस्थिता अद्यतनकार्यक्रमप्रस्तोत्री इयमहं लता। कोरोनामहामारी सङ्कटम् इदानीमपि पूर्णतो न दूरीभूतम्, अतः भवन्तः निवेद्यन्ते यत् कोरोना दिशानिर्देशानाम् अवश्यं कठोरतया च अनुपालनं कुर्वन्तु, मुखावरकं सन्धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानता अपि। सर्वादौ समारभामहे स्वीयात् प्रारम्भिकात् सुभाषितप्रभागात्। सुमधुरं स्वरसंवलितं सुभाषितं गायति नरेन्द्रदत्त सेमवालः। चलच्चित्तं चलो वित्तं चलज्जीवन यौवनम् चलाचलमिदं सर्वं कीर्तिर्यस्य स जीवति। इस संसार में कुछ भी लंबे समय तक नहीं ठहरता, चाहे वह धन हो, जीवन हो या फिर यौवन। केवल अच्छे व्यक्ति का नाम और कर्म ही इस संसार में लंबे समय तक जीवित रहते हैं। सुष्ठु भाषितं सुभाषितं श्रुत्वा प्रसंगं प्रति प्रवर्तामहे। प्रसंग प्रस्तुतकर्ता दिव्यानंद झाः। श्यामाम्बुदाभमरविन्दविशालनेत्रम् बन्धूकपुष्पसदृशाधरपाणिपादम् सीतासहायमुदितं धृतचापबाणम् रामं नमामि शिरसा रमणीयवेषम् दशरथकुलदीपो मेयबाहुप्रतापो दशवदनसकोपः क्षालिताशीर्षपापः त्रितसुररिपुतापो नन्दितानेकभूपो विगततिमिरपङ्को रामचन्द्र सहायः। साम्प्रतं वार्तासङ्कलन तत्परतां प्रदर्शयितुं कालः समायातः। तर्हि अविलम्बं प्रसारयति अस्मदीया सहयोगिनी डॉक्टर सुषमा स्वराजः इमाः साप्ताहिकीः प्रमुखाः वार्ताः। राष्ट्रपतिना प्रवर्तमान वर्षाय पद्म पुरस्काराः एससी बालासुब्रह्मण्यम, नरेन्द्र कपानी, मौलाना वहीदुद्दीनेभ्यः मरणोपरान्त प्रदत्ताः। भारतदेशेन अफगानिस्तानस्य स्थितिमालक्ष्य नवदिल्ल्यां क्षेत्रीय सुरक्षा सम्भाषणं समायोजितम्। स्वास्थ्यमन्त्रिणा मनसुख माण्डवीयवर्येणोक्तं यत् 90 देशेभ्यः सार्धसूच्यौषधप्रमाणपत्रे पारस्परिक सहमतिः सञ्जाता अस्ति। निर्वाचन आयोगेन महाराष्ट्र, कर्णाटक, तेलंगाना, आन्ध्रप्रदेश विधानपरिषदः कृते द्विवार्षिक निर्वाचन कार्यक्रमोद्घोषणा विहिता। राष्ट्रीय कोविड सूच्यौषध अभियानान्तर्गतं 900 कोटितोऽधिक कोविड रोधि टीकाकरणं सञ्जातम्। राष्ट्रपतिना रामनाथ कोविन्देन राज्यपालेभ्यः उपराज्यपालेभ्यश्च कोरोना योद्धृभ्यः कृते विहित विशिष्ट योगदानाय प्रशंसा सम्प्रसारिता। प्रधानमन्त्री नरेन्द्र मोदी भारतीय रिजर्व बैंकीय ग्राहक केन्द्रित पदक्षेपयोः शुभारम्भो विहितवान्। स्वास्थ्य मन्त्रालयेन अन्ताराष्ट्रिय वैमानिक सेवाभ्यः नूतन दिङ्निर्देशाः प्रकाशिताः। प्रशासनम् अरुणाचल प्रदेशे आजीविकायां परिष्काराय सीमवर्ति क्षेत्रेषु आधारभूत विनिर्माणाय प्रतिबद्धो वर्तते। विविध सूचनापरकं संसारं समीक्ष्य शिक्षाक्षेत्रीयं संसारं समीक्षितुं ज्ञानविज्ञान प्रभाग प्रसाराय चलामः युवराज भट्टरायिं प्रति।
अद्य अस्माभिः साकं सम्भाषणाय उपस्थितोऽस्ति संस्कृतवाङ्मय मनीषी साहित्यशास्त्रपारङ्गतः संस्कृतकविता गलज्जलिका कथा नाटक गद्यपद्य निबन्धादीनां विविधानां साहित्यिकविधानां कुशलरचनाकारः साहित्य अकादमी युवा पुरस्कारेण साकं विविधैः पुरस्कारैः सम्मानितः प्रसिद्धः युव साहित्यकारः डॉक्टर राजकुमार मिश्रवर्यः। असौ हरियाणा राज्यस्य पलवल क्षेत्रे बघौला मध्ये हरियाणा संस्कृत विद्यापीठस्य साहित्य विभागे सहायकाचार्यत्वेन कार्यपरः अस्ति। आचार्यवर आकाशवाणी पक्षतः भवते हार्दिकम् अभिनन्दनम्। भवतः सौजन्यजन्य सत्कारेण नितरां प्रीतोऽस्मि। भवतेऽपि धन्यवादाः। मान्य महोदय, सर्वादौ अहं ज्ञातुमिच्छामि यत् संस्कृत साहित्यलेखन क्षेत्रे भवतः पदार्पणं कथं कासु परिस्थितिषु च अजायत इति। कृपया स्वकीय साहित्य सृजन यात्रा विषये श्रोतृजनः प्रतिबोध्यन्ताम्। सुष्ठु पृष्ठं भवता युवकविना संस्कृत साहित्य लेखन क्षेत्रे मम पदार्पणं 2013 ख्रीष्टाब्दे अजायत। वस्तुतः यदाहं स्वीय उच्च शिक्षा प्राप्तये 2013 अब्दे काशीम् अगच्छं तदा तत्र अधीयानेन मया अनेके कवयः महाकवयः दृग्गोचरीकृताः, येषु अभिराज राजेन्द्र मिश्रः, शिवजी उपाध्यायः, रेवाप्रसाद द्विवेदी, रमाशंकर मिश्रः, मधुपः, मनदेव भट्टाचार्यः, हरिप्रसाद अधिकारी इति नामधेयाः कवयः मुख्याः वर्तन्ते। वस्तुतः तदानीम् एतेभ्यः कविभ्यः अहं नितरां प्रभावितो जातः। अतः काव्यशिक्षायै इमे गुरवः मया परामृष्टाः, बहुधा उपासिताः च। इमे गुरवः सदैव काव्यरचनायै मां भृशं प्रेरितवन्तः, अग्रे कृतवन्तश्च। शनैः शनैः मम काव्यव्यापारः इदानीं सुफलं फलति। महोदय, साहित्यशास्त्रस्य अध्यापको भवान्। अहं ज्ञातुमीहे यत् किं नाम साहित्यं, साहित्यस्य मानवसमाजाय लाभः कः इति विषयेऽपि संक्षिप्य प्रतिपाद्यताम्। सम्यक् आह भवान्। वस्तुतः साहित्यस्य व्युत्पत्तिं व्याख्यां च बहवो विद्वांसः कृतवन्तः। शब्दार्थयोः सहितयोः भावः साहित्यम्। अस्माकं काव्यशास्त्रे राजानकः कुन्तकः साहित्यं सम्यक् व्याख्याति। साहित्यमनयोः शोभा सालितां प्रति काप्यसौ अन्यूनानतिरिक्तत्व मनोहारिण्यवस्थितिः इति कथयित्वा। वस्तुतः साहित्यं मानवसमाजस्य सर्वविधं पथिप्रदर्शकं हिताहितोपदेशकरं भवति। साहित्ये यस्य कस्यापि पात्रस्य वर्णनमाध्यमेन विषमपरिस्थितः निर्गमनोपायः वर्णितो भवति। साहित्ये शुभाशुभयोः द्वयोर्वर्णनं भवति, किन्तु येन कर्मणा लोकहितं भवति लोकादरो भवति तत् कर्म शुभं, येन कर्मणा लोकस्य अहितं भवति अकल्याणं दुःखं वा भवति तत् अशुभं भवति। अतः शुभं पालनीयम् अशुभं च पुनः उपेक्षणीयम् इति उपदेशं साहित्यं रामादिवत् वर्तितव्यं न रावणादिवत् इति रूपेण प्रददाति। किंच साहित्यं वर्तमान समस्यायाः विमुक्तये शासनेन सह संवादं करोति। यदा कुत्रापि समाजे अन्यायो भवति तदा कविः स्वसाहित्येन स्वविरोध स्वरम् उत्थापयति, मुखरयति च। इत्थं साहित्येनैव मानवः बहविभ्यः समस्याभ्यः निदानं समाधानं वा प्राप्नोति। महोदय, सम्प्रति भवान् केषु संस्कृतकार्येषु साहित्यिकसाधनासु वा व्यापृतो वर्तते? कृपया उच्यताम्। भवन्तः जानन्त्येव कवेः कर्म काव्यं। कविः सदैव काव्यसाधनायां दत्तचित्तो भवति। मया निरन्तरं काव्यसर्जनाद्वारेण भगवती मल्लिकाक्षवाहिनी शारदा सेव्यते। किञ्चित् मासपूर्वमेव मम अभिनवः काव्यसङ्ग्रहः प्रकाशम् आनीतः, अभिज्ञानम् इति नाम्ना। अस्मिन् काव्यग्रन्थे 60 गलज्जलिकाः सङ्कलिताः वर्तन्ते। इदानीमपि बहव्यः रचनाः प्रकाशनद्वारि तिष्ठन्ति, येषु संगता इत्यभिधानः 50 गलज्जलिकानां सङ्ग्रहः वर्तते। एवमेव साहित्य अकादमीतः केशव मिश्र कृत प्रबोध चन्द्रोदयम् इति नाटकस्योपरि लिखितः एकः विनिबन्धः अचिरमेव प्रकाशितां यास्यति। एवमेव काले काले लिखितानां विविध विषयेषु मुक्तकानाम् एकः सङ्ग्रहोऽपि प्रकाशं यस्यति। डॉक्टर राजकुमार वर्य, अधुना संस्कृत साहित्य लेखने किं किं नूतनं भवता विभाव्यते? कृपया उच्यताम्। अत्यन्तम् उपयोगी भवतः प्रश्नः।
वस्तुतः मया स्वकाव्ये नूतनता एव आश्रीयते। विषयवस्तु स्यात् विधा पालनं वा स्यात् उभयत्र नावीन्यं वाञ्छामि। अभिज्ञान नामके स्वकीये काव्यसंग्रहे मया तालकं मुद्रिकां च अधिकृत्य काव्यं रचितम्। एवमेव मया अनेकेषु नवीनेषु विषयेषु काव्यं लिखितं। गलज्जलिकायां मया सृग्वणी छन्दसः अनुष्टुप् छन्दसः च बहुधा प्रयोगः कृतः। एवमेव विधान्तरलेखनमपि मह्यं भृशं रोचते। मया हिन्द्याः घनाक्षरी छन्दसः संस्कृतकवितायां प्रयोगः कृतः। अनया नूतनतया एव वस्तुतः संस्कृतस्य सरलता प्रासंगिकता च सूच्येते। मिश्रवर्य, संस्कृतं सर्वसाधारणजनेभ्यः दूरे किमर्थमस्ति? संस्कृतस्य पुनः प्रतिष्ठापनार्थं किमस्ति विधेयं संस्कृतानुरागिभिः इति विषये भवतः किमस्ति मन्तव्यम्? उत्तमः प्रश्नः एषः। वस्तुतः इदानीं युगं किञ्चित् परिवर्तितम् इव विभावयामि। मन्ये संस्कृतस्य क्षरणकालः गतप्रायः। यतोहि इदानीं संस्कृतस्य अनेके विश्वविद्यालयाः महाविद्यालयाः च छात्रसम्पन्नाः वर्तन्ते। इदानीम् अनेके संस्कृतज्ञाः सम्यक् कवयन्तो दृष्टिपथम् अवतरन्ति। अतः संस्कृतसंवर्धनयुगमेव मन्ये। तथापि संस्कृते इतोपि सम्वर्धः स्यात् इति पक्षः चिन्तनीयः एव। इदानीं संस्कृतं लोकप्रियतां गमयितुम् अनेके संस्कृतज्ञाः तत्पराः सन्ति। एवमेव संस्कृत भारती इति संस्था सरल संस्कृत शिक्षण माध्यमेन महनीयं कार्यं करोति, येन बहुलक्षमिताः जनाः संस्कृतं भाषन्ते शिक्षन्ते च। संस्कृत विद्यालये विश्वविद्यालये च अध्यापकाः सरल संस्कृत माध्यमेन अध्यापनं कुर्युः चेत् तेनापि संस्कृत विकासः भवितुमर्हति। संस्कृतस्य भाष्यमाणं स्वरूपं स्थापयितुं कीदृशाः प्रयत्नाः अस्माभिः विधेयाः, कृपया तदपि श्रोतृजनेभ्यः प्रतिपाद्यताम्। सरल संस्कृत माध्यमेन पारस्परिकः व्याकरण नियम सम्मतः सततं वार्तालापः। कक्षायां संस्कृतस्य अध्यापनं हिन्द्यां न स्यात्, प्रत्युत संस्कृत माध्यमेनैव स्यात्। एवं प्रयत्नेन भाषायाः स्वरूपं स्थापयितुं शक्यते अस्माभिः। अस्माभिः साकं सम्भाषणाय भवते आकाशवाणी पक्षतः भूरि भूरि धन्यवादाः। नमो नमः। भवते आकाशवाण्यै श्रोतृजनेभ्यश्च मम पक्षतोऽपि सन्तु धन्यवादाः। संस्कृतानुरागिणः नूनम् एतैः संस्कृतशास्त्रसम्बद्धैः विचारैः लाभान्विताः भवेयुः। श्रोतारः संस्कृतेन लाभान्विताः, संस्कृतक्षेत्राय समर्पिताः सेवाव्रतिनः, संस्कृतप्रेमिणः च संस्कृतस्य प्रचाराय प्रत्यहनि कर्मलग्नाः सन्ति। अत्र दिग्दर्शनक्रमे संस्कृतजगतः श्रोष्यामः कार्यक्रमाः। प्रस्तुतकर्ता पुरुषोत्तम शर्मा। उत्तरप्रदेशस्य मेरठनगरस्थे चौधरी चरण सिंह विश्वविद्यालये 7 दिवसीयः व्याससमारोहः आयोजितः। अत्रावसरे गुरुवासरे कविसमवायोऽपि अभवत्। प्रतिष्ठितैः राष्ट्रियकविभिः विविधाः कविताः प्रस्तुताः। केन्द्रीय संस्कृत विश्वविद्यालयस्य जम्मूस्थिते श्रीरणवीरपरिसरस्य शिक्षाशास्त्रविभागेन नवम्बर् 11 राष्ट्रियशिक्षादिवसः परिपालितः। स्वतन्त्रभारतस्य प्रथमशिक्षामन्त्रिणः डॉ. अबुल कलाम आजादस्य जयन्त्यवसरे अयं कार्यक्रमः आयोजितः। अस्मिन् कार्यक्रमे उपस्थितैः गणमान्यैः शिक्षासम्बद्धाः निजविचाराः प्रकटिताः। सम्मान्याः संस्कृतप्रेमिणः, अग्रिमः बालमनोवल्लरी प्रसारणप्रभागः अस्ति। तर्हि अधुना डॉ. सुषमा स्वराजः बालानां मनोमोदाय किं विशिष्टम् आदाय आगता अस्ति इति श्रोतुं सरामः अग्रे। अद्य अहम् एकां कवितां श्रावयामि, यया डॉ. रमाकान्त शुक्ल महोदयेन विरचिता अस्ति। अभिमान धना विरयोपेता शालीना भारत जनताहं कुशिलादपि कठिना कुसुमादपि सुकुमारादपि भारत जनताहं निवसामि समस्ते संसारे मन्ये च कुटुम्बं वसुन्धरां प्रियः श्रेयः च चिनुम्युभयं सुविवेका भारत जनताहं
विज्ञानधनाहं ज्ञानधना साहित्यकला सङ्गीतपरा अध्यात्मसुधा तटिनी स्नानैः परिपूता भारत जनताहम्। श्रोतारः, एकं भारतं श्रेष्ठं भारतम् इत्यस्मिन् संभागे भाषात्रये पञ्चवाक्यानि शिक्षयति मम सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति इदं जगत् 7 खण्डेषु विभक्तमस्ति। पहला वाक्य है यह संसार 7 खंडों में विभाजित है। भोजपुरी में ई संसार 7 खंड में पटलबा। द्वितीयं वाक्यमस्ति तेषु खण्डेषु भारतं भरतखण्डे विद्यते। दूसरा वाक्य है इन खंडों में से हमारा देश भारत भरत खंड में विद्यमान है। भोजपुरी में एक खंड में से हमनी के देश भारत भरत खंड में बाटे। तृतीयं वाक्यमस्ति भारतस्य राजधानी दिल्ली नगरम वर्तते। तीसरा वाक्य है भारत की राजधानी दिल्ली है। भोजपुरी में भारत के राजधानी दिल्ली है। चतुर्थं वाक्यमस्ति देहल्याः प्राचीन नाम इंद्रप्रस्थम आसीत्। चौथा वाक्य है दिल्ली का प्राचीन नाम इंद्रप्रस्थ था। भोजपुरी में दिल्ली के पुरान नाम इंद्रप्रस्थ रहे। पंचमं वाक्यमस्ति इंद्रप्रस्थम पांडवानाम अपि राजधानी आसीत्। पांचवा वाक्य है पांडवों की राजधानी भी इंद्रप्रस्थ थी। भोजपुरी में पांडव सन की राजधानियों इंद्रप्रस्थ रहे। धन्यवादाः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे, चलो एक इरादा करते हैं, चलो कुछ वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। इदानीम् अस्य सप्ताहस्य इतिहासपरकं वैशिष्ट्यं श्रूयन्ताम्। एतस्मिन् अन्वीक्षिकी अनुभागे नवम्बर मासस्य 11 दिनाङ्के स्वतन्त्रभारतस्य प्रथमशिक्षामन्त्री डॉक्टर मौलाना अबुल कलामः जन्म अलभत। अतः दिनाङ्कोऽयं राष्ट्रियशिक्षादिवसत्वेन सङ्घोषितः अस्ति। अस्य मासस्य 14 दिनाङ्कः बालदिवसत्वेन परिपाल्यते। भारतस्य प्रथमप्रधानमन्त्रिणः जवाहरलाल नेहरू वर्यस्य जन्मदिवसोपलक्ष्ये अयं बालदिवसः मान्यते। नवम्बर 15 तिथौ भगवतः बिरसा मुण्डायाः जन्मजयन्ती परिपाल्यते। साम्प्रतं दिवसोऽयं जनजातीय गौरवदिवसत्वेन सङ्घोषितः। सम्प्रति एतदङ्कीया अवसानवेलास्ति आगता। कार्यक्रमस्य विषये स्वीय प्रतिक्रियाः अवश्यं प्रेषयन्तु भवन्तः। तेन प्रस्तुतिक्रमे अभिनवम् उत्साहम् अवाप्य इतोपि कुशलतां प्रदर्शयितुं सिद्धाः भवामः वयम्। अस्माकम् ईमेल सङ्केतोऽस्ति sanskriptaahikee@gmail.com। सम्प्रति एतदङ्कीया अवसानवेलास्ति आगता। अग्रिमे सप्ताहे नूतनं क्रमम् आदाय